प्रथमं तावदेतद्विचारणीयं यद् नाट्यलेखनकार्यशालायाः आयोजनं कथं करणीयम्। नाट्यलेखनकार्यशालायाः आयोजनस्य मम मतेन अयमेव आदर्शः विधिर्भवितुमर्हति यद् ये उदयमानाः नाट्यकाराः सन्ति, युवरचनाकाराः, युवानो नाट्यकाराः सन्ति, ते स्वं स्वं नाटकं तत्र पठेयुः। ये नाट्यप्रवीणाः विशेषज्ञाः भवेयुः, ते तैः लिखितेषु नाट्यप्रबन्धेषु संशोधनं कुर्युः। अयमेव विधिः तेन प्रत्यक्षं प्रशिक्षणं भवितुमर्हति। अनन्तरं तैः लिखितानां नाटकानां यथा योग्यं तस्यामेव कार्यशालायाम् अभिनेत्रिभिः प्रदर्शनं कारणीयम्। तेन ते जानीयुः यद् अस्माकं नाट्यं सफलं वर्तते वा न वा, अस्मद्रचना सफला वर्तते वा न वा। अथवा अयमपि विधिर्भवितुमर्हति यत् तस्यामेव कार्यशालायां सम्मिल्य सङ्गताः ये युवनाट्यकाराः सन्ति, ते तत्रैव प्रतिदिनं किमपि लिखन्तु। यत् तैः लिखितं नाट्यं तस्य संशोधनं विशेषज्ञाः तत्रैव कुर्वन्तु। अयमपि विधिर्भवितुमर्हति। अयमेव वस्तुतः नाट्यलेखनप्रशिक्षणस्य उपादेयो विधिः स्यात्। शास्त्रानुशीलनेन उत्तमं नाटकं लिखितुं शक्यते इति आवश्यकं नास्ति। शास्त्रानुशीलनम् उपादेयं भवितुमर्हति, विशिष्य नाट्यशास्त्रस्य अनुशीलनं तु तत्र उपकारकं भवितुमर्हत्येव। किन्तु यैः शास्त्राणि नैव अधीतानि तैरपि नाटकानि तु अत्यन्तमेव उत्तमानि विरचितान्येव। हिन्दीभाषायाम् अन्यासु भाषासु अत्यन्तमेव समर्थानि नाटकानि, प्रभुविष्णूनि नाटकानि तत्र लिख्यन्ते, प्रयोज्यन्ते। प्रथमं तावत् नाटकस्य प्रयोजनं किम्? रङ्गमञ्चे यस्य अवतरणं भवितुमर्हति, दृश्यकाव्यं वर्तते, तो दृश्यं च श्रव्यं च भवेत् अवश्यं। तो रङ्गमञ्चावतारणाय अधिरङ्गमञ्चं स्वकीयं सौन्दर्यं यद् उन्मीलयति तादृशं काव्यं नाटकं भवेत्, रूपकं वा भवेत्। अतएव रङ्गमञ्चस्य यः प्रविधिर्वर्तते तस्मिन् प्रविधौ अवश्यमेव किञ्चित् ज्ञानं तस्य प्रविधे भवेत्। ये रचनाकाराः, नाट्यरचनाकाराः सन्ति, येषां मनसि एतादृशी महत्वाकांक्षा वर्तते यत् नाट्यकर्तृत्वेन अस्माकं यशः भवेत्, ते रङ्गमञ्चे नाट्यानि कथं कुशलैः नाट्यनिर्देशकैः कुशलैः अभिनेत्रीभिः प्रयोज्यन्ते इति अवश्यं पश्येयुः। ये नाट्यप्रवीणाः विशेषज्ञाः सन्ति तेषां सान्निध्यम् अवाप्य तेषां सान्निध्ये परिमार्जनं कुर्युः यद्यद् लिखितं नाट्यं तैः। किन्तु नाट्ये रुचिः अवश्यं भवेत्। यथा काव्यरचनायै प्रतिभा, व्युत्पत्तिः, अभ्यासः इति हेतुत्रयम् अपेक्षते, तथैव नाट्यलेखने रुचिः, नाट्यस्य अवतारणाय यादृशी कल्पना भवति। रङ्गमञ्चस्य अवतारणं, रङ्गमञ्चस्य कापि परिकल्पना स्वकीये हृदये, स्वकीये मानसे अवश्यं तस्य भवेत्। यद् नाट्यं यद् मया लिख्यते, यद् विरच्यते, तस्य प्रयोगः कथं स्यात्, तस्य हृदयमेव रङ्गायेत। हृदयरङ्गमञ्चे तस्य नाटकस्य अवतारं विधाय कथं तस्य प्रयोगं स्यात् इति कल्पयन् यदि लिखति तर्हि तेन प्रयोगाय साधीयसी तस्य नाट्यरचना भवेत्। यतोहि प्रयोगप्रधानं हि नाट्यं प्रयोगाय भवति। पाठ्यकाव्यं तु भिन्नं, पाठ्यान्यपि नाटकानि क्वचित् भवन्ति, किन्तु पाठनाय लिखितं तर्हि नाटकं किम्? नाटकस्य तु लक्षणम् एतदेव यत् नटनाय यद् लिखितं तदेव नाटकम्, अन्यथा तु काव्यं स्यात्। यत् केवलं पठनाय वर्तते, श्रावयितुम् एव लिख्यते श्लोकादिकं, तत्तु श्रव्यकाव्यं भवेत्। नाटकं तु दृश्यकाव्यं। तो दृश्यकाव्यं यदि विलिख्यते, नाटकं यदि विलिख्यते, तर्हि रङ्गमञ्चस्य यः प्रविधिर्वर्तते तस्य अवश्यमेव किञ्चित् ज्ञानम् अवश्यमेव भवेत्। कामं तेन अभिनयः स्वयं नैव करणीयः। किन्तु ये प्राचीनाः संस्कृतनाट्यकाराः सन्ति ते सर्वे मया स्वकीयं नाटकं कस्मैचित् सूत्रधाराय देयं, सः प्रयोगं कुर्यात् इति ध्यैव नाटकं लिखन्ति स्म।
अस्माकं नाटकानि कक्षासु पाठ्यक्रमे पाठयिष्यन्ते इति धिया तु तैः नाटकानि नैव विलिखितानि कालिदासादिभिः भवभूत्यादिभिः। ते स्वयं सूत्रधारेभ्यः समर्पयन्ति स्वकीयं नाटकम्, अथवा अभिरूपभूयिष्ठा परिषद् भवति। राज्ञः सभायां विक्रमादित्यस्य सभायाम् अभिरूपभूयिष्ठा परिषद् वर्तते, तस्य पुरतः ये राजकीयाः ये कुशीलवाः सन्ति ते कालिदासस्य नाटकं प्रयोजयन्ति। भवभूतेः नाटकानि तत्र कालप्रिय नाथस्य यात्रायां प्रयुज्यन्ते। सूत्रधारा कथयति यत् कीदृशी अनुकंपा वर्तते महाकवेः भवभूतेः यत् तेन स्वकीयं रूपकम् अस्मभ्यं समर्पितं। तो नाट्यकारः सूत्रधाराय समर्पयति, तद्ध्यैव नाटकं विरचयति यदयं प्रयोगः कुर्यात्। तो प्रयोगः कथमयं कुर्यात् इत्यपि तेन चिन्ता करणीया स्यात्। यतोहि प्रयोगक्षमं यदि न भवति, प्रयोगाय क्षोधक्षमत्वं यदि तत्र न स्यात्, तर्हि नाटकं साधु न स्यात्। अतएव प्रयोगविज्ञानस्यापि परिचयः स्यात्। ये किन्तु ततः प्राक् तेन लोकस्य अध्ययनं करणीयम्। लोकः कथं प्रवर्तते, संसारः कथं प्रवर्तते, संसारस्य कीदृशी वर्तते गतिः, साम्प्रतिकः समाजः कीदृशः वर्तते, प्राचीनकालिकः समाजः कीदृशः आसीत्। यदि पौराणिकं कथावस्तु आदाय नाटकं लिखितु कामो वर्तते, तर्हि प्राचीनकालिकस्य समाजस्य अवगतिः अवबोधः स्यात्, प्राचीनकथानां विशिष्य अध्ययनं स्यात्, प्राचीनपात्राणि कीदृशानि भवन्ति, तेषां वेशभूषादिकम् अपि कीदृशम् आसीत्, तेषां व्यवहारः कीदृशम् आसीत् इति ज्ञानं तस्य अवश्यं स्यात्। अतएव नाट्यशास्त्रस्य अध्ययनमपि ततः करणीयम्। तेन यतोहि नाट्यशास्त्रं तादृशः ग्रन्थः वर्तते यत् न केवलं नटानां शिक्षायै अपि तु कवीनामपि शिक्षायै विरचितं भरतमुनिना। कविनटशिक्षार्थमेवेदं सर्वं प्रकरणम् इति अभिनवगुप्तेन अभिनवभारत्यां लिखितं। नाट्यशास्त्रमिदं नटानां शिक्षायै वर्तते, किन्तु कवीनामपि प्रशिक्षणाय वर्तते। कवीनां कृते बहवः निर्देशाः भरतमुनिना अत्यन्तमेव उपादेयाः। ते तादृशाः सार्वकालिकाः सार्वभौमाः निर्देशाः सन्ति, येषाम् अवधानं यान् प्रति अवधानं सर्वे नाट्यकाराः संस्कृते वा लिखेयुः, अन्यासु भाषासु वा लिखेयुः, तेषाम् अवश्यमेव ज्ञानं प्राप्तव्यम्। लोकस्य अध्ययनाय अपि भरतमुनिना अयं निर्देशः प्रदत्तः यत् लोकव्यवहारस्य अध्ययनम् अवश्यमेव नटैः करणीयम्। यत् शास्त्रेण न ज्ञायेत तत् लोकात् अर्जयेत्, तस्य ज्ञानं लोकात् अर्जयेत् इत्यपि तत्र सर्वस्य विधेः सर्वस्यापि नाट्यविधेः नाट्यलेखनविधिर्वा स्यात्, नाट्यप्रयोगविधिर्वा स्यात्, तस्य सर्वस्य साकल्येन ज्ञानं तस्मिन् नदीष्णता वा केवलं शास्त्रेण नैव प्राप्तुं शक्यते इति भरतमुनिः स्वयं कथयति। यत् शास्त्रेण नैव ज्ञातुं शक्यते तस्य ज्ञानं लोकात् प्राप्नुयात्। अतएव तत्र लोकः प्रमाणं, लोको वेदस्तथाध्यात्मम् इति प्रमाणं त्रिविधं तत्र निर्दिष्टम्। त्रिविधं प्रमाणं नाट्यशास्त्रस्य कृते निर्दिष्टं, तत्र लोकः प्रथमं प्रमाणं निर्दिष्टं। तो लोकस्य अध्ययनं तु इदं प्रथमतया करणीयमेव। नाट्यकारो वा भवेत्, प्रयोक्ता अभिनेता वा भवेत्, यतोहि त्रैलोक्यस्यास्य सर्वस्य नाट्यं भावानुकीर्तनं। न केवलम् एकस्य लोकस्य अपि तु त्रिलोक्याः चित्रणं भवति, त्रिलोक्याः देशकालादिकं तत्र नाट्ये अवतार्यते इति सर्वस्य लोकस्य सर्वविधस्य लोकस्य ज्ञानं ये नाट्यं लेखितु कामाः सन्ति तैः प्राप्तव्यम्। अनन्तरं च भरतमुनिना आदर्शं नाटकं कथं भवेत् इति स्वरूपं तत्र असकृत् मुहुर्मुहुः नाट्यशास्त्रे प्रतिपादितं। तस्य चर्चा अस्यां कार्यशालायां भविष्यत्येव, सापि चर्चा अवश्यम् उपादेया स्यात् इति अहं विश्वसिमि। अत्र समयः तथा नास्ति, समयाभावात् केवलं दिङ्निर्देशमात्रं विधाय अहं विरंस्यामि। ऊनविंशतितमे अध्याये नाट्यशास्त्रे दशरूपकविधानं प्रतिपादितं। तेन कीदृशं रूपकं लेखनीयम् इति चयनं करणीयं। नाटकं वा मया लेखनीयं, प्रहसनं वा मया लेखनीयं, बाणो वा मया लेखनीयः, समवकारो वा डिमो वा, अथवा आधुनिकपद्धतिर्या वर्तते, आधुनिक्यो विधायाः सन्ति, रेडियो प्ले वा वर्तेत्, आकाशवाणी रूपकं वा भवेत्, अथवा अन्यत् रूपकं भवेत्, एकांकी रूपकं भवेत्,
तेषामपि अध्ययनं करणीयम्। अन्यासु भाषासु यानि यादृशानि नाटकानि लिख्यन्ते तेषां नाटकानामपि अध्ययनं संस्कृते लिखन्ति तर्हि अवश्यं करणीयम्। अन्यथा तु यादृशः कालः वर्तते तदनुरूपं नाट्यरचना न भवेत्। किन्तु भरतमुनिना या दिक् प्रदर्शिता वर्तते सा तु सार्वकालिकी दिक् वर्तते। तत्र महती उपादेयता वर्तते भरतमुनेः। ये निर्देशाः सन्ति तेषाम्। ऊनविंशतितमे अध्याये दशानां रूपकाणां लक्षणानि पञ्चावस्था अर्थोपक्षेपकादि एतत् सर्वं निरूप्य अन्ततः कथितं यद् नाटकं भवति परिपूर्णं समग्रं यद् नाटकं भवति यत् समग्रं सौन्दर्यं यस्मिन् नाटके विलसति तादृशं नाटकं कीदृशं स्यात्। पञ्चसन्धि चतुर्वृत्ति चतुष्षष्ट्यङ्ग संयुतं षट्त्रिंशल्लक्षणोपेतं गुणालङ्कारभूषितं महारसं महाभोगम् उदात्तवचनान्वितं महापुरुषसञ्चारं साध्वाचारजनप्रियं सुश्लिष्टसन्धिसंयोगं सुप्रयोगं सुखाश्रयं मृदुशब्दाभिधानं च कविः कुर्यात्तु नाटकम्। पञ्चसन्धयः अवश्यं भवेयुः। यतो हि समग्रं जीवनं निरूपणीयं। जीवने यथा पञ्चावस्थाः भवन्ति, आरम्भः भवति, तत् सङ्घर्षाः भवन्ति, अभ्युन्नतिर्भवति, पुनः प्रत्युहाः भवन्ति, तथैव मुखं प्रतिमुखं गर्भ विमर्श उपसंहारः इति पञ्चसन्धयो भवन्ति। आरम्भयत्नप्राप्त्याशा नेताप्ति फलागमश्चेति पञ्चावस्थाः भवन्ति। अत्र समग्रं जीवनदर्शनमपि शैवदर्शने या पञ्चकृत्यानि यानि प्रतिपादितानि भगवतः शिवस्य सृष्टिरचनायां तानि पञ्चकृत्यान्यपि अत्र समावेश्यन्ते। जीवनस्य या नानादशाः सन्ति तान्यपि अत्र पञ्चावस्थानां समावेशेन पञ्चसन्धीनां समावेशेन तत्र तासां समावेशः तेषां सन्धीनां तासाम् अवस्थानां च समावेशः जायते। अतएव पञ्चसन्धयः सम्पूर्णे नाटके यदि प्रहसनं नैव लेखनीयं, नाटकं यदि लेखनीयं तर्हि पञ्चसन्धयः अवश्यं तत्र स्युः। चतस्रः वृत्तयः स्युः, चतुष्षष्टिसन्ध्यङ्गानि तत्र स्युः, षट्त्रिंशल्लक्षणानि स्युः। एतानि लक्षणानि अत्यन्तमेव उपादेयानि सन्ति। तत्र नाना घटनाप्रसङ्गाः कथम् आवर्ताः विवर्ताश्च घटनाप्रसङ्गानां विरच्यन्ते इति षट्त्रिंशल्लक्षणानाम् अनुशीलनेन ज्ञायते। एतानि षट्त्रिंशल्लक्षणानि नाट्यशास्त्रस्य 16 अध्याये निरूपितानि सन्ति। गुणालङ्कार विभूषितम् अवश्यमेव तत्र काव्यं भवेत्, रसैः परिपूर्णं भवेत्, सर्वेपि रसाः तत्र भवेयुः, महारसं भवेत् इति तत्र कथितं। तस्य कः आशयः इति अहं संक्षेपेण वदिष्यामि। महाभोगं विस्तारः तत्र भवेत् तस्य नाटकस्य, उदात्तवचनानि तत्र भवेयुः, औदात्यं तत्र भवेत्, तत्र जीवनस्य निम्नता चरित्रस्य अपकर्षः नैव प्रदर्श्येत, उदात्तत्वं अवश्यं प्रदर्श्येत। एतादृशं नाटकं यत्र मार्दवमपि भवेत्, यत्र उदात्तता भवेत्, भव्यता भवेत्, एतादृशं नाटकं कविभिः रचनीयम् इति निर्देशः वर्तते। यद् महारसम् इति विशेषणं प्रयुक्तं तस्य कृते अन्यत्र भरतमुनिना लिखितं यद् नैयेकरसजं काव्यं नैकभावैकवृत्तिकं विमर्दे रागमायाति प्रयुक्तं हि प्रयत्नतः। एतत् 7मे अध्याये भावाध्याये प्रोक्तं यत् एकरसजं काव्यं न भवेत्। काव्यम् इति तु नाटकं। यद्यद् नाटकं भवति, नाटकं वा प्रकरणं वा भवति, तत्र केवलम् एक एव रसः न भवेत्। यदि शृङ्गारः अङ्गी वर्तते तथापि तत्र अन्ये 8 एव रसाः अवश्यम् अङ्गतया आगच्छेयुः, निरूपिताः भवेयुः। यतो हि रसानां विमर्दे एव रागः आयाति इति भरतमुनिना प्रोक्तं। ये रङ्गकर्मिणः सन्ति, ये प्रयोक्तारः सन्ति ते जानन्ति यत् एकेन रसेन तु लोकानां तथा तन्मयी भवनं वा तथा आकर्षणं वा जनतायाः रुचे न भविष्यति। तत्र किञ्चित् बीभत्सोऽपि भवेत्, किञ्चित् भयानकोऽपि भवेत्, तत्र कौतुकमपि भवेत्, विस्मयोऽपि भवेत्, अद्भुतो रसोऽपि भवेत् इति सर्वेपि रसाः तत्र स्युः। कामं वीरो रसो वा अङ्गी स्यात्, शृङ्गारो वा अङ्गी स्यात्, अथवा करुणोऽपि वा अङ्गी स्यात् यथा बहुभूते उत्तरामचरिते। किन्तु केवलम् एकेन रसेन तु एकरसता जायेत इति कृत्वा नानारसानां सम्मर्दं कविः कथं रचयेत् इति दिक् कापि भरतमुनिना प्रदर्शिता। अन्यच्च संवादयोजना अवश्यमेव अनुशीलनीया। ये निर्देशाः सन्ति भरतमुनेः मर्यादायाः रक्षणं कथं नाट्यकारेण रङ्गकर्म
निरतैः प्रयोक्तृभिः वा करणीयः इत्यपि निर्देशाः भरतमुनिना प्रदत्ताः सन्ति। न कार्यं शयनं रङ्गे नाट्यधर्मं विजानता केनचित् वचनार्थेन अङ्कच्छेदो विधीयते इति तत्र शयनं नैव प्रदर्शनीयम् इति स्वपिति यदि क्वचित् आयाति तर्हि तथापि शयनं न करोति तत्र यः अभिनेता वर्तते वस्तुतः शयनं नैव करोति शयनं नाटयति क्वचित् किन्तु निद्रायाः तत्र प्रदर्शनं नैव करणीयं संभोगस्य चुम्बनस्य आलिङ्गनस्य दूराध्वानं वधं युद्धम् इति दशरूपके तेन धनञ्जयेन लिखितं दूरदेशगमनं नैव तत्र प्रदर्शनीयं यतोहि रङ्गमञ्चस्तु लघु भवति तत्र नाट्यकारेणापि दूरदेशगमनस्य दृश्यं तत्र नैव नियोजनीयं यदि दूरं गच्छति अन्यस्मिन् नगरे अन्यं नगरं यदि अन्यत् नगरं यदि गच्छति तर्हि अङ्कच्छेदं विधाय अन्यस्मिन् नगरे उपस्थितिः तत् निदर्शनीया मालविकाग्निमित्रे तु राजा राज्यसभायां वर्तते मालविकायाः दर्शनं चलितनाट्यस्य दर्शनं तेन करणीयं चलितनाट्यदर्शनाय गच्छामः इति तत्र उक्त्वा तत्रैव प्रथमाङ्कः अवसीयते द्वितीयाङ्के नाट्यशालायां प्राप्नोति तो राज्यसभायाः नाट्यशाला गमनम् एव भवति एतादृशे गमनेपि प्रथमस्य अङ्कस्य छेदं विधाय द्वितीयाङ्कः तत्र आरभ्यते अतएव इयमपि तत्र अवधारणीयं एतादृशाः ये निर्देशाः सन्ति चुम्बनालिङ्गनं चैव तथा गुह्यं च यद् भवेत् दन्तच्छेद्यं नखच्छेद्यं नेवी संस्रणमेव च इत्यादिकं भोजनस्य दृश्यमपि प्रायशः नैव चित्रीयते तेन तत्र तथा प्राचीनकालिकेषु नाटकेषु यादृशी परम्परा आसीत् तत्रापि प्राचीननाटकेषु भोजनं कुर्वतां पात्राणां चित्रणं प्रायशः नैव कृतं तो सलिलक्रीडा लज्जाकरं चेत् यद्भवति तस्य निरूपणं नैव करणीयम् अन्यच्च नाट्यस्य प्राणः भवति वाची वागेव तत्र शय्या भवति नाट्यस्य सर्वं नाट्यं वाचि विश्रान्तं भवति तत्र संवादरचना कीदृशी भवेत् संवादाः प्राणवन्तः स्युः प्रत्येकः शब्दः किमपि तत्र भावं प्रबोधयेत् किमपि बिम्बं वा विरचयेत् एतादृशी संवादरचना करणीया सामान्या या भाषा भवति यथा भाषणं ददामि मम भाषा यादृशी स्खलन्ती वर्तते सामान्या भाषा वर्तते तादृशी भाषा तु नाट्ये नैव भवितुमर्हति तो नाट्ये विशिष्टा भाषा भवति नाट्यस्य भाषा कीदृशी भवेत् इति परिज्ञानाय भासस्य रूपकाणाम् अध्ययनं करणीयम् कालिदासस्यापि अध्ययनं करणीयं किन्तु भाषा अत्यन्तमेव प्रवीणः संवादरचना यादृशी तस्य वर्तते अतएव भाषा अत्यन्तमेव लोकप्रिया वर्तते आधुनिके रङ्गमञ्चे ये प्रयोक्तारः सन्ति ते भाषस्य ऊरुभङ्गं वा कर्णभारं वा मध्यम व्यायोगं वा बहुशः प्रयोजयन्ति ये चाक्याराः सन्ति केरलेषु ते कालिदासस्य रूपकाणि नैव प्रयुञ्जते बहुशः ते भासस्य रूपकाणि प्रयोजयन्ति यतोहि यादृशी प्राणवती भाषा भासस्य वर्तते एकस्मिन्नेव लघुवाक्ये बृहज्जीवनम् असौ समावेशयति एकम् उदाहरणं मया दीयते अनन्तरं विरम्यते पञ्चरात्रं नाटकं वर्तते तत्र विराटनगरे पाण्डवाः छद्मवेषेण उषिताः प्रायशः एकं वर्षम् अवसितम् अनन्तरं च कौरवैः आक्रमणं विहितं गवाहरणं कृतम् अयम् उत्तरः कुमारः तत्र बृहन्नलां सारथिं विधाय गच्छति युद्धाय अनन्तरं च विजयी भूत्वा यतोहि असौ स्वयं नैव युध्यति तत्रापि ये संवादाः सन्ति युधिष्ठिरस्य यदि बृहन्नला गच्छति तर्हि स्वयं गम्यताम् इति असौ कथयति स्वयं प्रेषितां कुमारः उत्तरः युद्धाय इति कथयति एतादृशानि वाक्यानि तत्र सन्ति किन्तु यदा विजयी भूत्वा कुमारः आगच्छति बृहन्नला च अर्जुन रूपं स्वकीयं प्रकटीकरोति विराट् अत्यन्तमेव ग्लान्याभिभूता कथयति यद् मया मम पुत्री भवता शिक्षिता एक वर्षं यावत् तस्याः सान्निध्यं भवता अवाप्तम् अतएव मम पुत्र्याः हस्तं भवान् गृह्णातु इति असौ प्रस्तावयति युधिष्ठिरः एकमेव वाक्यं तत्र कथयति एतद् अवनतं शिरः एतादृशं वाक्यम् अस्य कः अर्थः ये एतादृशी मार्मिकता वर्तते अनेन प्रस्तावेन मम शिरः अवनतम्
अत्र सर्वं निगूढं वर्तते। कीदृशा भावाः तत्र निगूढाः वर्तन्ते। अयं विराट् राजा शङ्कते यत् अर्जुनेन अयं पुरुषः वर्तते बृहन्नलावेशधारी, मम पुत्र्याः सकाशम् अयं वर्षं यावत् उषितः गुरुरूपेण, अवश्यं कश्चन एतादृशः सम्बन्धः स्यात् अनयोः, ते विवाहः एव करणीयः इति एतादृशी तस्य शङ्का मनसि वर्तते। मम अनुजस्य चरित्रम् अधिकृत्य शङ्का कृता इति ज्ञात्वा एकमेव वाक्यं तत्र स्वगतं वर्तते युधिष्ठिरस्य, एतद् अवनतं शिरः। अनन्तरं च अर्जुनः कथयति यत् मया इयं भवतां कन्या पुत्रीरूपेण शिक्षिता, अतः मम पुत्रस्य अभिमन्योः कृते एनां स्वीकरोमि इति असौ कथयति। तदा युधिष्ठिरः कथयति एतद् उन्नतं शिरः, एतद् मम शिरः इदानीम् उन्नतिं गतं, हमारा सिर गर्व से ऊंचा हो गया इति एकमेव एकेनैव वाक्येन अर्जुनस्य चरित्रं, युधिष्ठिरस्य कीदृशी चिन्ता, एते सर्वे भावाः विश्रान्ताः भवन्ति। ये योग्याः प्रेक्षकाः भवन्ति ते जानन्ति यत् एतद् अवनतं शिरः, एतद् उन्नतं शिरः, एतेन किं किं कथितं युधिष्ठिरेण। एतादृशानि वाक्यानि सागरमुज्झित्वा कुत्र महानद्यवतरति इति एकेनैव वाक्येन प्रियं वदया किं किं न कथितं। एतादृशानि सारगर्भितानि वाक्यानि ये जीवनस्य सकलापि विडम्बना सकलापि गतिः जीवनगतिः जीवनस्य उच्चावचाः प्रवाहाः ज्ञायेरन्, एतादृशानि वाक्यानि तत्र ये कुशलाः नाट्यकाराः सन्ति ते स्वकल्पनया भाषायाः अध्ययनेन लोकाः कथं भाषां व्यवहरन्ति, ये शिष्टाः जनाः सन्ति ते कीदृशीं साध्वीं भाषां प्रयुञ्जते इति सर्वम् अध्ययनं कृत्वा संवादरचनां तादृशीं कुर्युः इत्येव कथयित्वा अत्र अहं विरमामि। सर्वेभ्यो भूयो भूयो धन्यवादाः। नमो नमः।